इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्रमोदी अद्य राष्ट्रिय प्रौद्योगिकी दिवसमालक्ष्य 800.5 लाख करोड़ रूप्यकाणां विविध वैज्ञानिक परियोजनानां शिलान्यासं कृत्वा राष्ट्राय समर्पितवान्। भारतीय चिकित्सानुसन्धान परिषद आयुष मन्त्रालयः च एकीकृत चिकित्सा क्षेत्रे स्वास्थ्यानुसन्धाने सहयोगं वर्धितुं परस्पर सन्धि ज्ञापनं हस्ताक्षरितवन्तौ। मार्ग परिवहन राजमार्ग मंत्री नितिन गडकरी प्रोक्तवान् यत् भारतस्य ऑटो क्षेत्रम् अग्रिमेषु पञ्चवर्षेष् अमेरिका चीन देशौ विहाय विश्वे प्रथमस्थाने भविता। अपि च आईपीएल इति क्रिकेट स्पर्धायां अद्य 7:30 वादने ईडन गार्डन्स क्रीडांगणे कोलकाता नाइट राइडर्स दलं राजस्थान रॉयल्स दलं सम्मुखीकरिष्यति। प्रधानमन्त्री नरेन्द्रमोदी अद्य राष्ट्रिय प्रौद्योगिकी दिवसमालक्ष्य 800.5 लाख करोड़ रूप्यकाणां विविध वैज्ञानिक परियोजनानां शिलान्यासं कृत्वा राष्ट्राय समर्पितवान्। नवदिल्ल्यां कार्यक्रमावधौ प्रधानमन्त्री भारते कृतानां वैज्ञानिक प्रौद्योगिक प्रगतीनां प्रदर्शिन्याः उद्घाटनम् अपि कृतवान्। सः अस्मिन्नवसरे मूल्यपत्रकस्य स्मृतिमुद्रायाः च लोकार्पणं कृतवान्। अस्य वर्षस्य राष्ट्रिय प्रौद्योगिक दिवस समारोहे अटल इनोवेशन मिशन इत्यस्मिन् विशिष्ट ध्यानं प्रदत्तमस्ति। अस्मिन् अवसरे सम्बोधयन् प्रधानमन्त्री प्रोक्तवान् यत् अद्य भारतं नूतन चिन्तनेन समग्र दृष्टिकोणेन च सह अग्रे वर्धते। सः प्रतिपादितवान् यत् भारतं प्रौद्योगिकी स्ववर्चस्व स्थापनाय माध्यमरूपेण नावलोकयति, अपि तु देशस्य विकासपथं द्रुतगत्या सह योजयितुं सशक्त माध्यमरूपेण पश्यति। सः प्रोक्तवान् यत् विगतेष् नववर्षेष् विज्ञान प्रौद्योगिक्योः क्षेत्रयोः एकः सुदृढाधारः प्रतिष्ठापितः। अवधेयं यत् राष्ट्रिय प्रौद्योगिकी दिवसः 98-99 शतमाब्दे जाता पोखरण परमाणु परीक्षणानां वर्षग्रन्थि प्रतीकत्वेन मान्यते। भारतीय चिकित्सानुसन्धान परिषद आयुष मन्त्रालयः च एकीकृत चिकित्सा क्षेत्रे स्वास्थ्यानुसन्धाने सहयोगं वर्धितुं परस्पर सन्धि ज्ञापनं हस्ताक्षरितवन्तौ। अस्मिन् अवसरे स्वास्थ्यमन्त्री डॉ मनसुख मांडविया प्रोक्तवान् यत् अनेन सन्धि ज्ञापनेन एकीकृत चिकित्सायाः विकासे महत्वपूर्ण योगदानं प्राप्स्यते। सः प्रोक्तवान् यत् एतत् सन्धि ज्ञापनं पारम्परिक ज्ञानम् आधुनिक अनुसन्धानेन सह योजयिष्यति। सहैव आयुर्वेदं वैज्ञानिक साक्ष्याधारे स्वपरिचयं प्रतिष्ठापयितुं प्रोत्साहयिष्यति। आयुषमन्त्री सर्वानन्द सोनोवालः प्रोक्तवान् यत् एतत् सन्धिज्ञापनं साक्ष्याधारित अनुसन्धान क्षमताः इतः अपि सुदृढं करिष्यति। मार्ग परिवहन राजमार्ग मन्त्री नितिन गडकरी प्रोक्तवान् यत् भारतस्य ऑटो क्षेत्रम् अग्रिमेष् पञ्चवर्षेष् अमेरिका चीन देशो विहाय विश्वे प्रथमस्थाने भविता। असौ कथितवान् यत् भारतं पूर्वमेव जापान देशात् अग्रे अस्ति। श्री गडकरी इत्यनेन नवदिल्ल्यां भारतीय उद्योग परिसंघस्य कार्यक्रमं सम्बोधयन् इयं वार्ता कथिता। असौ पुनः प्रोक्तवान् यत् प्रशासनेन एतस्य कल्याणकारी योजनायै ध्यानं प्रदीयते। बांग्लादेशेन ढाकायां मई मासस्य 12-दिनांकतः 13-दिनांकपर्यन्तं प्रचाल्यमानस्य 6तमस्य हिन्द महासागर सम्मेलनस्य आतिथ्यं करिष्यते। भूयोऽपि 25 देशानाम् उच्चस्तरीय प्रशासनस्य प्रतिनिधिमण्डलानि विचारकः च अस्मिन् सम्मेलने भागं ग्रहीष्यन्ति इति आशास्ति। अस्य सम्मेलनस्य उद्घाटनं प्रधानमन्त्री पदासीना शेख हसीना करिष्यति। एतदनन्तरं सा सायम् अतिथीनां सम्माने रात्रिभोजस्य आतिथ्यं करिष्यति। उपवेशनेऽस्मिन् हिन्द महासागर क्षेत्रस्य देशानां मध्ये सहयोगं प्रबलीकर्तुं विभिन्नेष् विषयेष् चर्चां विधास्यति। बांग्लादेशस्य विदेशराज्यमन्त्रिणा शहरयार आलम इत्यनेन बुधवासरे संसूचितं यत् सम्मेलने प्रायशः 50+100 वैदेशिक अतिथयः भागं भजिष्यन्ति, येष् D8 सार्क विम्स्टेक सम्बद्धाः प्रतिनिधयः सम्मिलिताः भविष्यन्ति। विदेशमन्त्री डॉ एस जयशंकरः शुक्रवासरे ढाकायां सम्मेलनस्य उद्घाटनसत्राय मुख्यभाषणं प्रदास्यति।
सहैव बांग्लादेशे स्वकीये प्रवासावधौ असौ प्रधानमन्त्रिणा शेख हसीनया सह वार्ताम् अपि विधास्यति। संस्कृत वार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयम् कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ newsonair इति चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। बंगाल की खाड़ी इत्यत्र विनिर्मितं गभीर बलस्य क्षेत्रं चक्रवाते परिवर्तितम्। मोचाख्यः अयं चक्रवातः पोर्ट ब्लेयर क्षेत्रात् न्यूनातिन्यूनं 500 किलोमीटर मितं सुदूरं पश्चिम दक्षिण पश्चिम दिशि अपि च बांग्लादेशे कॉक्स बाजार स्थलस्य दक्षिण दक्षिण पश्चिम दिशि न्यूनातिन्यूनं 12 किलोमीटर मितं सुदूरं अवस्थितः अस्ति। ऋतुविभागस्य महानिदेशकः मृत्युंजय महापात्रा आकाशवाणीं सूचितवान् यत् चक्रवातः इतोऽपि तीव्रगत्या अद्य मध्यरात्रिं यावत् भीषण चक्रवाते परिवर्तितुं शक्नोति। सः प्रोक्तवान् यत् चक्रवातस्य तटीय राज्ययोः ओडिसा आन्ध्रप्रदेशयोः कः अपि प्रभावः न द्रक्ष्यते। अयं चक्रवातः बांग्लादेश म्यांमार तटयोः अग्रे वर्धिष्यति। यद्यपि चक्रवातकारणेन गभीरे समुद्रतले स्थिति प्रतिकूलतां यास्यति। श्री महापात्रा प्रोक्तवान् यत् रविवासरं यावत् बंगाल की खाड़ी क्षेत्रस्य दक्षिण पूर्वयोः मध्यक्षेत्रे च अण्डमान सागरे सर्वविधाः नौकाः मत्स्यजीविनः च समुद्रं न यातुं संचेतिताः। पाकिस्ताने पूर्व प्रधानमन्त्री इमरान खानस्य समर्थकैः कृते उपद्रव मध्ये ह्यः पाकिस्तानस्य तहरीके इंसाफ पीटीआई दलस्य फवाद चौधरी, असद उमर, उमर सरफराज चीमा, अली जैदी, अकरम उस्मान चेत्यादयः वरिष्ठ नेतारः निगडिताः। एतेषां निगडनम् इमरान खानस्य निगडनस्य अग्रिम दिवसे संजातम्। पीटीआई दलं प्रोक्तवान् यत् सुरक्षाबलैः सह जाते संघर्षे तस्य 47 कार्यकर्तारः मारिताः, अपि च 1,000 कार्यकर्तारः च निगडिताः। विधिव्यवस्थां स्थापयितुं विविधक्षेत्रेषु सैन्यबलानि संस्थापितानि। अस्मिन् मध्ये अशान्त पाकिस्ताने स्थित्यावलोकनं कृत्वा अमेरिका कनाडाभ्यां सह विविधदेशैः स्वकीय नागरिकेभ्यः दूतावासकर्मिभ्यः च यात्रा परामर्शः प्रकाशितः। विदेश राज्यमंत्री वी मुरलीधरन अद्य प्रोक्तवान् यत् केरल सर्वकारस्य निरुत्तरदायी व्यवहारेण विगत रविवासरे तानूर क्षेत्रे 22 जनान् मृत्युमुखं प्रति नीता नौका दुर्घटना संजाता। मलप्पुरम क्षेत्रे पीड़ित परिवारैः सह मेलनं विधाय विदेश राज्यमंत्री वार्ताहरान् संसूचितवान् यत् सुरक्षा नियमान् विरुध्य अनिवार्य स्वीकृतिं विनैव च समारब्धा नौकायात्रा सेवा अस्याः दुर्घटनायाः कारणभूता संजाता। सः प्रोक्तवान् यत् अधुना यावत् कः अपि अस्यै दुर्घटनायै दोषभाजनेन नोद्घोषितः। सः प्रोक्तवान् यत् राज्य सर्वकारेण गेह पर्यटनं संवर्धितुं जनजीवनं हानौ न प्रक्षेतव्यम् आसीत्। पंजाब आरक्षिबलेन अस्मिन् सप्ताहे अमृतसरस्य स्वर्णमन्दिरं निकषा जातस्य त्रयस्य विस्फोटक पदार्थस्य प्रसंगे 5 निगडिताः। एतेषु अद्य प्रातः स्वर्ण मन्दिरस्य समीपे जातः विस्फोटः अपि सम्मिलितः आसीत्। पंजाब आरक्षी महानिदेशकेन गौरव यादवेन अमृतसरे संवाददातृन् सम्बोधयता कथितं यत् एतैः 5 स्वकीयापराध अपि स्वीकृतः। सः पुनः अवोचत् यत् अस्य प्रकरणस्य निरीक्षणं वैज्ञानिकरीत्या प्रचलति। आईपीएल इति क्रिकेट स्पर्धायाम् अद्य 7:30 ईडन गार्डन्स क्रीडांगणे कोलकाता नाइट राइडर्स दलं राजस्थान रॉयल्स दलं सम्मुखी करिष्यति। यः चेन्नय्याः एमए चिदम्बरम क्रीडांगणे संजातायां प्रतिस्पर्धायां चेन्नई सुपर किंग्स दलेन दिल्ली कैपिटल्स दलं 27 पराजितम्। मुख्यवार्ताः पुनरेकदा। प्रधानमन्त्री नरेन्द्र मोदी अद्य राष्ट्रिय प्रौद्योगिकी दिवसमालक्ष्य 8,500,000,000,000 विविध वैज्ञानिक परियोजनानां शिलान्यासं कृत्वा राष्ट्राय समर्पितवान्। भारतीय चिकित्सानुसन्धान परिषद आयुष मन्त्रालयः च एकीकृत चिकित्सा क्षेत्रे स्वास्थ्यानुसन्धाने सहयोगं वर्धितुं परस्पर सन्धिज्ञापनं हस्ताक्षरितवन्तौ।